पश्यन्ते पञ्चदा पश्यन्सदा वारुणे च सद्भावेन वारुणे च व्यवस्थया मण्डले ओम आवाहयामि शिवं ओम आवाहयामि जीवं जीवं सर्वगतं विभुं पञ्चदा वसुन्दे पञ्चदा वसुन्धरा वारुणे च सद्भावेन वारुणे च व्यवस्थया मण्डलेषु साधु प्रविशदु नमस्ते। ओमस्य श्री केतु भट्टारक्ष जीवं व्याहृतिदा प्रजापति छन्द ओम भूरोष केतु महाग्रह देवता अद्यवनवास पूर्व संकल्पिता अभिष्ट सिद्ध्यर्थो साधि प्रतिवक्ताय केतु महाग्रहाय पूजा कर्मणि विधिः। ओम धूम्रसन्नाय विद्महे धूम्रपन्नाय धीमहि तन्नो केतु प्रचोदयात् साधि प्रतिवक्ताय केतु महाग्रहाय नमः। आगच्छत। ओम साधि प्रतिवक्ताय केतु महाग्रहाय नमः। साधि।